हे विष्णुरक्षास्तोत्रम् अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। उरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम। पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत बेतालग्रहराक्षसा। पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः। ऊर्ध्वमिन्दिवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमसन्निभः। आग्नेयामरविन्दाक्षो मूसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्री तरुणादित्यसन्निभः। ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः। अधश्च पद्मनाभो मे सहस्रांशुसमप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः। स्वबाह्याभ्यन्तरे देहमव्यादामोदरो हरिः। एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरम्। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। एवं रक्षां विधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरेर्मन्त्र वगीष्वेवं विधिर्मतः। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। उरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम। पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत बेतालग्रहराक्षसा। पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमूतसन्निभः। ऊर्ध्वमिन्दिवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमसन्निभः। आग्नेयामरविन्दाक्षो मूसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्री तरुणादित्यसन्निभः। ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः। अधश्च पद्मनाभो मे सहस्रांशुसमप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात्
पाशहस्तो पराजितः शबाह्याभ्यन्तरी देहमव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्ष्यां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्र वगीष्वेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत बेतालग्रहराक्षसा पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणसङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमसन्निभः आग्नेयामरविन्दाक्षो मूसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्री तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभापायात् पाशहस्तो पराजितः शबाह्याभ्यन्तरी देहमव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्ष्यां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्र वगीष्वेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत बेतालग्रहराक्षसा पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणसङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमसन्निभः आग्नेयामरविन्दाक्षो मूसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्री तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः
अधश्च पद्मनाभूमि सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभापायात् पाशहस्तो पराजितः शबाह्याभ्यन्तरी देहमव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्ष्यां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्र वगीष्वेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत बेतालग्रहराक्षसा पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमसन्निभः आग्नेयामरविन्दाक्षो मूषली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्री तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभापायात् पाशहस्तो पराजितः शबाह्याभ्यन्तरी देहमव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्ष्यां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्र वगीष्वेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत बेतालग्रहराक्षसा पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमसन्निभः आग्नेयामरविन्दाक्षो मूषली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्री
तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभा सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभापायात् पाशहस्तो पराजितः सबाह्याभ्यन्तरी देहमव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्ष्यां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्र वगीष्वेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत बेतालग्रहराक्षसा पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणसङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमसन्निभः आग्नेयामरविन्दाक्षो मूषले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्री तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभा सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभापायात् पाशहस्तो पराजितः सबाह्याभ्यन्तरी देहमव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्ष्यां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्र वगीष्वेवं विधिर्मतः अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः उरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधक निर्भयो जायते भूत बेतालग्रहराक्षसा पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रभः पश्चान्नारायणसङ्खी नीलजीमूतसन्निभः
ऊर्ध्वमिन्दिवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलधृग्विष्णुः पद्मकिञ्जलकमशन्निभः आग्नेयामरविन्दाक्षो मूषले मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्री तरुणादित्यसन्निभः ईशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिशायुधः विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशु समप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः शबाह्याभ्यन्तरे देहमव्यादामोदरो हरिः एवं सर्वत्र निश्छिद्रं नाम 12 पञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्ष्यां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरेर्मन्त्र वगीष्वेवं विधिर्मतः।